श्री गणेशाय नमः। अथ श्री संकष्टमोचन स्तोत्र। सिंदूरपूररुचिरो बलवीर्य सिंधुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनातिदावदहनो वरदो वरेण्यः संकष्टमोचन विभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथिता ऋचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभूरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः संवर्तोद्यतवारिदोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं संकष्टमोचन विभुः स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनं मङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तवशतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः संकष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमद्देवार्पणमस्तु। सिंदूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनातिदावदहनो वरदो वरेण्यः संकष्टमोचन विभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथिता ऋचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः
श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घना घनघटा विकटाट्टहासः श्रीकृष्णपक्षभरिणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभूरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवर्तोद्यतवारिदोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभुस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनं मङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमद्देवार्पणमस्तु। सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनातिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घना घनघटा विकटाट्टहासः श्रीकृष्णपक्षभरिणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभूरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवर्तोद्यतवारिदोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः
रक्षः पिशाच भयनाशन मामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचन विभुस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनं मङ्गलवारणाय दाम्पत्यदीर्घसुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमद्देवार्पणमस्तु। सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनातिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभूरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः संवर्तोद्यतवारिदोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाच भयनाशन मामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचन विभुस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनं मङ्गलवारणाय दाम्पत्यदीर्घसुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमद्देवार्पणमस्तु। सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनातिदावदहनो वरदो वरेण्यः
शङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरिणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभूरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः संवर्तोद्यतवारिदोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभुस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनं मङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमद्देवार्पणमस्तु। सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनातिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरिणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो
मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभूरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः संवर्तोद्यतवारिदोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभुः स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमद्देवार्पणमस्तु। सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनातिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभूरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः संवर्तोद्यतवारिदोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभुः स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे
कल्याणसाधनं मङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः संकष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमद्देवार्पणमस्तु। सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनातिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभूरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः संवर्तोद्यतवारिदोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभुः स्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनं मङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमद्देवार्पणमस्तु। सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनातिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः
द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरिणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभूरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः संवर्तोद्यतवारिदोद्धतरवः प्रोच्चैर्गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभुस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमद्देवार्पणमस्तु। सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनातिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरिणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभूरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः
वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवर्तोद्यतवारिदोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनं मङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमद्देवार्पणमस्तु। सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्रीः दीनातिदावदहनो वरदो वरेण्यः सङ्कष्टमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषश्रीः लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवप्रमथिता ऋचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभूरुदञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोधिदेशम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः संवर्तोद्यतवारिदोद्धतरवः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचनविभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनं मङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समुनिचिन्त्य पठेत् सुधीरः
तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रम् शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमद्देवार्पणमस्तु।